इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः सागर पोखरेलः। आदौ मुख्य वार्ताः। गृहमन्त्रिणा अमित शाहेन उक्तं यत् देशस्य सीमावर्ति क्षेत्रेषु आधारभूत संरचनाः दृढ़ीकर्तुं सर्वकारस्य उच्च प्राथमिकता वर्तते। राज्यसभायाः सभापतिना एम वेंकैया नायडुना संसदः मानसून सत्रात् पूर्वं विभिन्न दलनेतृणां उपवेशनम् अद्य सायंकाले समायोजितमस्ति। प्रधानमन्त्रिणा नरेन्द्रमोदिना गुजरात राज्ये दृश्यश्रव्य माध्यमेन नैकाः परियोजनाः उद्घटिताः, राष्ट्राय च समर्पिताः। राष्ट्रव्यापि सूच्यौषध वितरण अभियानान्तर्गतं देशे साम्प्रतं यावत् प्रायशः 40 कोटिमितेभ्यः जनेभ्यः सूच्यौषधं वितरितमस्ति। मिजोरम सर्वकारेण श्वः आरभ्य जुलाई मासस्य 24 दिनांकं यावत् कठोरपूर्णपिधानस्य घोषणा कृतास्ति। अपि च ओलम्पिक क्रीडायां भारतीय हॉकी दलस्य नेतृत्वं 21 वर्षानन्तरं कस्मैश्चित् पंजाबवासिने क्रीडकाय प्रदत्तम्। प्रिय श्रोतारः, समस्तेऽपि देशे पुनः समेधमानेन विकराल कोरोना संक्रमणेन जनसामान्याः भयाकुलाः दरीदृश्यन्ते। अतः भवन्तः प्रार्थ्यन्ते यत् सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, असावधानतां नैवाचरन्तु, सहैव सुरक्षायाः संकल्पत्रयं नूनमेव परिपालयन्तु। मुखावरकं सन्धारयन्तु, दैहिकदौर्यं परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि सावधानतापि। वार्ताः विशदीकृत्य। गृहमन्त्रिणा अमितशाहेन उक्तं यत् देशस्य सीमावर्ति क्षेत्रेषु आधारभूत संरचनाः दृढ़ीकर्तुं सर्वकारस्य उच्च प्राथमिकता वर्तते। अमुना अद्य नवदिल्ल्यां सीमा सुरक्षाबलस्य 18वें स्थापना दिवस समारोहस्य अवसरे आयोजितेऽस्मिन् कार्यक्रमे उक्तं यत् प्रधानमन्त्री मोदी मनुते यत् सीमावर्ति क्षेत्रेष् आधारभूत संरचनाः दृढ़ीकरणेनैव देशं सुरक्षितं कर्तुं शक्यते। श्रीशाहेन निर्वर्तमान यूपीए सर्वकारस्य काले प्रवृत्तानां कार्याणाम् उल्लेखः कुर्वन् उक्तं यत् 18वें 2000वर्षात् 14वें 2000वर्षेष् सीमाक्षेत्रे केवलं 37 किलोमीटर परिमितमेव मार्गः विनिर्मितः। परन्तु प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे साम्प्रतं यावत् 14,500 किलोमीटर परिमितादपि अधिक मार्गनिर्माणस्य कार्यं सम्पन्नमस्ति। श्रीशाहः अग्रे एतदपि उक्तवान् यत् अर्धसैनिकबलानाम् आवागमन प्रक्रियां सरलीकर्तुं यूपीए सर्वकारेण केवलं एकमेव भूमिमार्गः विनिर्मितम् आसीत्, परन्तु मोदी सर्वकारेण अद्यावधि 6 भूमिमार्गाः विनिर्मिताः, अपि च 19 भूमिमार्गाः निर्माणाधीनाः सन्ति। संसदः मानसून सत्रस्य पूर्वं राज्यसभायाः सभापतिना वेंकैया नायडुना अद्य सदने विभिन्न दलनेतृणाम् उपवेशनम् आयोजितमस्ति। उपवेशनेऽस्मिन् संसदः सत्रस्य कार्यक्रमविषये चर्चां प्रवर्तयिष्यते। ध्यातव्यमस्ति यत् संसदः मानसून सत्रं सोमवासरतः प्रारप्स्यते। अस्मिन् सत्रे लोकसभायाः राज्यसभायाश्च 19 उपवेशनानि भविष्यन्ति। प्रधानमन्त्रिणा नरेन्द्रमोदिना गुजरात राज्ये दृश्यश्रव्यमाध्यमेन नैकाः परियोजनाः उद्घटिताः, राष्ट्राय च समर्पिताः। प्रधानमन्त्री नरेन्द्रमोदी उक्तवान् यत् सर्वकारस्य उद्देश्यं केवलं प्रस्तर प्रतिदर्श निर्माणं नैव अपितु एतादृश्याः संरचनायाः विकासः अस्ति याः स्वस्यां विशिष्टा भवेत्। प्रधानमन्त्री ह्यः सायं दृश्यश्रव्यप्रणालिकया गुजरातस्य गांधीनगर अहमदाबादयोः नैकासां परियोजनानां उद्घाटनावसरे, राष्ट्राय समर्पणावसरे च भाषमाणः आसीत्। श्रीमान् मोदी उक्तवान् यत् आधुनिक विकासः जनेभ्यः उत्तम सौविध्यानि प्रापयितुं क्रियन्ते। प्रधानमन्त्री नरेन्द्रमोदी ह्यः गुजरातराज्ये पुनर्विकसितस्य गांधीनगर रेलकस्थानस्य उपरि विनिर्मितस्य 5-तारकीय आवासगृहभवनस्य उद्घाटनं व्यदधात्।
केन्द्रीय स्वास्थ्य मन्त्रालयेन उक्तं यत् देशे कोविड सक्रिय प्रकरणेष् निरन्तरम् अपचिति दृश्यते तथा च संक्रमणात् स्वस्थतावाप्तौ परिष्कार अपि परिदृश्यते। ह्यः नवदिल्ल्यां वार्ताहरान् सम्बोधयन् स्वास्थ्य मन्त्रालयस्य संयुक्त सचिव लव अग्रवाल उक्तवान् यत् विगते अहोरात्रे कोरोना संक्रमणस्य 41,000 प्रकरणानि समक्षम् आयातानि। मिजोरम सर्वकारेण श्वः आरभ्य जुलाई मासस्य 24 दिनांकं यावत् कठोर पूर्णपिधानस्य घोषणा कृतास्ति। सप्तदिनात्मकं इदं पूर्णपिधानं आइजोल नगर निगम क्षेत्रेष् प्रवर्तयिष्यते। पूर्णपिधानावसरे राज्य सर्वकारस्य कार्यालयाः व्यक्तिगत कार्यालयाश्च पिहिताः भविष्यन्ति। आधारभूत आवश्यकता सम्बद्ध सेवाः एव उद्घटिताः भविष्यन्ति। वित्तकोषाः पत्रकार सेवाश्च न्यूनतम उपस्थित्या सह उद्घटिताः भविष्यन्ति। राज्यस्य अन्येषु क्षेत्रेषु जिल्ला प्रशासनं स्थानीय स्थित्याधारेण पूर्णपिधानस्य निर्णयं स्वीकरिष्यति। संस्कृतवार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ च न्यूज ऑन एआईआर चलदूरभाषीय चरिष्टुतन्त्रेऽपि श्रुतिगम्यो भविष्यति। कृषकेभ्यः तेषामेव भाषायां यथोचिते काले सूचना प्रदायकस्य किसान सारथी इत्यस्य अन्तर्जालीय मञ्चस्य प्रारम्भः जातः। सर्वकारेण ह्यः किसान सारथी इत्यस्य अन्तर्जालीय मञ्चस्य प्रारम्भः कृतः येन कृषकेभ्यः तेषामेव भाषायां यथोचिते काले उचित सूचना प्राप्तेः सौविध्यं लभ्येत। भारतीय कृषि अनुसन्धान परिषदः ICAR इत्यस्य 93वें स्थापना दिवसावसरे कृषि मन्त्री नरेन्द्र सिंह तोमरः, इलेक्ट्रॉनिक्स तथा च सूचना प्रौद्योगिक मन्त्री अश्विनी वैष्णवः संयुक्त रूपेण किसान सारथी इति मञ्चस्य शुभारम्भं कृतवन्तौ। केन्द्र प्रशासनेन कृष्णा गोदावर्योः नदी प्रबन्धन संस्थानयोः अधिकार क्षेत्राणि अधिसूचितानि। एतद् अन्तर्गतं जलशक्ति मन्त्रालयेन तेलंगाना आन्ध्र प्रदेशयोः गोदावरी कृष्णा नद्योः सूचीबद्ध परियोजनानां प्रशासन विनियमन संचालन रक्षणानां प्रकरणे उभयोः संस्थयोः अधिकार क्षेत्राणि अधिसूचितानि। एतेन पदक्रमेण उभयोः राज्ययोः जल संसाधनानां विवेकपूर्ण उपयोगः सुनिश्चितः भवेत् इत्याशास्ति। ओलम्पिक क्रीडायां भारतीय हॉकी दलस्य नेतृत्वं 21 वर्षानन्तरं कस्मैश्चित् पंजाब वासिने क्रीडकाय प्रदत्तम्। पंजाब आरक्षि उपाधीक्षकः मनप्रीत सिंह टोक्यो ओलम्पिक क्रीडास् भारतीय हॉकी दलस्य नेतृत्वं करिष्यति। सः भारतीय दलस्य ध्वजवाहकः भविष्यति। पंजाबस्य खेलमन्त्रिणा राणा गुरमित सोढिना उक्तं यत् पुरुषाणां ओलम्पिक हॉकी दले मनप्रीत सिंहेन सह पंजाबतः हरमनप्रीत सिंह, रूपिंदर पाल सिंह, हार्दिक सिंह, शमशेर सिंह, दीरप्रीत सिंह, गुरंजन्त सिंह, मनदीप सिंहश्च चयनिताः सन्ति। तेनोक्तं यत् ओलम्पिकाय महिला हॉकी दले अपि पंजाबस्य गुरजीत कौरः अपि चयनिता वर्तते। अपरत्र रूसस्य सोची नगरे चतुरंग विश्व चषक क्रीडास्पर्धायां भारतस्य ग्रैंड मास्टरः अधिवान भास्करन आर प्रगणानन्दा च तृतीय चक्रं सम्प्राप्तवन्तौ। द्वितीय चक्रे प्रगणानन्देन आर्मेनियायाः ग्रैंड मास्टरं गैब्रियल सर्गिक्सियन 2-0 अंकैः पराजितम्। अधिवान भास्करन च पराग्वे देशस्य डेलगाडो रश्मिरेजम 22 एव परिचालनैः पराजितम् इति वार्ताः।